जुहोति यजमानं यजमानं जुहोति जुहोति यजमानमेवैव यजमानं जुहोति जुहोति यजमानमेव यजमानमेवैव यजमानं यजमानमेवो भजत उभजत एव यजमानं यजमानमेवो भजतः एवो भजत उभजत एवैवो भजतः पशुभिः पशुभिरुभजत एवैवो भजतः पशुभिः उभजतः पशुभिः पशुभिरुभजत उभजतः पशुभिः परि परि पशुभिरुभजत उभजतः पशुभिः परि पशुभिः परि परि पशुभिः परिगृह्णाति गृह्णाति परि पशुभिः परिगृह्णाति पशुभिरिति पशुभिः परिगृह्णाति गृह्णाति परि परिगृह्णाति कृतयजुः कृतयजुर्गृह्णाति परि परिगृह्णाति कृतयजुः गृह्णाति कृतयजुः कृतयजुर्गृह्णाति गृह्णाति कृतयजुः संभृतसंभारः संभृतसंभारः कृतयजुर्गृह्णाति गृह्णाति कृतयजुः संभृतसंभारः कृतयजुः संभृतसंभारः संभृतसंभारः कृतयजुः कृतयजुः संभृतसंभार इति संभृतसंभारः कृतयजुः संभृतसंभार इति कृतयजुरिति कृतयजुः संभृतसंभार इति संभृतसंभारः संभृतसंभार इत्याहुराहुरिति संभृतसंभारः संभृतसंभार इत्याहुः संभृतसंभार इति संभृतसंभारः इत्याहुराहुरिति इत्याहुर्ननाहुरिति इत्याहुर्न आहुर्ननाहुराहुर्न संभृत्या संभृत्या नाहुराहुर्न संभृत्या आह न संभृत्या संभृत्या न संभृत्या संभारा संभारा संभृत्या न संभृत्या संभाराः संभृत्या संभारा संभारा संभृत्या संभृत्या संभारा न संभारा संभृत्या संभृत्या संभारा न संभृत्या इति संभृत्या आह संभारा न संभारा संभारा न यजुर्यजुर्न संभारा संभारा न यजुः संभारा इति संभाराः न यजुर्यजुर्न न यजुः कर्तव्यं कर्तव्यं यजुर्न न यजुः कर्तव्यं यजुः कर्तव्यं कर्तव्यं यजुर्यजुः कर्तव्यमिति कर्तव्यं यजुर्यजुः कर्तव्यमिति कर्तव्यमिति कर्तव्यं कर्तव्यमित्यथो अथो इति कर्तव्यं कर्तव्यमित्यथो इत्यथो अथो इति इत्यथो खलु खल्वथो इति इत्यथो खलु अथो खलु खल्वथो अथो खलु संभृत्या संभृत्या खल्वथो अथो खलु संभृत्या आह अथो इत्यथो खलु संभृत्या संभृत्या खलु खलु संभृत्या एवैव संभृत्या खलु खलु संभृत्या एव संभृत्या एवैव संभृत्या संभृत्या एव संभारा संभारा एव संभृत्या संभृत्या एव संभाराः संभृत्या इति संभृत्या एव संभारा संभारा एवैव संभाराः कर्तव्यं कर्तव्यगो संभारा एवैव संभाराः कर्तव्यं संभाराः कर्तव्यं कर्तव्यगो संभाराः संभाराः कर्तव्यं यजुर्यजुः कर्तव्यगो संभाराः संभाराः कर्तव्यं यजुः संभारा इति संभाराः कर्तव्यं यजुर्यजुः कर्तव्यं कर्तव्यं यजुर्यज्ञस्य यज्ञस्य यजुः कर्तव्यं कर्तव्यं यजुर्यज्ञस्य यजुर्यज्ञस्य यज्ञस्य यजुर्यजुर्यज्ञस्य समृद्ध्यै समृद्ध्यै यज्ञस्य यजुर्यजुर्यज्ञस्य समृद्ध्यै यज्ञस्य समृद्ध्यै समृद्ध्यै यज्ञस्य यज्ञस्य समृद्ध्यै पुनर्निष्कृतः पुनर्निष्कृतः समृद्ध्यै यज्ञस्य यज्ञस्य समृद्ध्यै पुनर्निष्कृतः समृद्ध्यै पुनर्निष्कृतः पुनर्निष्कृतः समृद्ध्यै समृद्ध्यै पुनर्निष्कृतो रथो रथः पुनर्निष्कृतः समृद्ध्यै समृद्ध्यै पुनर्निष्कृतो रथः समृद्ध्या इति समृद्ध्यै पुनर्निष्कृतो रथो रथः पुनर्निष्कृतः पुनर्निष्कृतो रथो दक्षिणा दक्षिणा रथः पुनर्निष्कृतो रथो दक्षिणा पुनर्निष्कृत इति पुनः निष्कृतः रथो दक्षिणा दक्षिणा रथो रथो दक्षिणा पुनरुत्स्योतं पुनरुत्स्योतं दक्षिणा रथो रथो दक्षिणा पुनरुत्स्योतं दक्षिणा पुनरुत्स्योतं पुनरुत्स्योतं दक्षिणा दक्षिणा पुनरुत्स्योतं वासो वासः पुनरुत्स्योतं दक्षिणा दक्षिणा पुनरुत्स्योतं वासः पुनरुत्स्योतं वासो वासः पुनरुत्स्योतं पुनरुत्स्योतं वासः पुनरुत्सृष्टः पुनरुत्सृष्टो वासः पुनरुत्स्योतं पुनरुत्स्योतं वासः पुनरुत्सृष्टः पुनरुत्स्योतमिति पुनः उत्स्योतं वासः पुनरुत्सृष्टः पुनरुत्सृष्टो वासो वासः पुनरुत्सृष्टो नड्वान् नड्वान् पुनरुत्सृष्टो वासो वासः पुनरुत्सृष्टो नड्वान्
पुनरुत्सृष्टो नड्वान् नड्वान् पुनरुत्सृष्टः पुनरुत्सृष्टो नड्वान् पुनराधेयस्य पुनराधेयस्य नड्वान् पुनरुत्सृष्टः पुनरुत्सृष्टो नड्वान् पुनराधेयस्य पुनरुत्सृष्ट इति पुनः उत्सृष्टः अनड्वान् पुनराधेयस्य पुनराधेयस्य नड्वान् नड्वान् पुनराधेयस्य समृद्ध्ये समृद्धे पुनराधेयस्य नड्वान् नड्वान् पुनराधेयस्य समृद्ध्ये पुनराधेयस्य समृद्धे समृद्धे पुनराधेयस्य पुनराधेयस्य समृद्धे सप्त सप्त समृद्धे पुनराधेयस्य पुनराधेयस्य समृद्धे सप्त पुनराधेयस्येति पुनः आधेयस्य समृद्धे सप्त सप्त समृद्धे समृद्धे सप्तदे दे सप्त समृद्धे समृद्धे सप्तदे समृद्ध्या इति समृद्ध्यै सप्तदे दे सप्त सप्तदे अग्ने अग्ने दे सप्त सप्तदे अग्ने ते अग्ने अग्ने दे अग्ने समिधः समिधो अग्ने दे अग्ने समिधः अग्ने समिधः समिधो अग्ने अग्ने समिधः सप्त सप्त समिधो अग्ने अग्ने समिधः सप्त समिधः सप्त सप्त समिधः समिधः सप्त जिह्वा जिह्वा सप्त समिधः समिधः सप्त जिह्वाः समिध इति समिधः सप्त जिह्वा जिह्वा सप्त सप्त जिह्वा इति जिह्वा सप्त सप्त जिह्वा इति जिह्वा इति जिह्वा जिह्वा इत्यग्निहोत्रमग्निहोत्रमिति जिह्वा जिह्वा इत्यग्निहोत्रम् इत्यग्निहोत्रमग्निहोत्रमिदेत्यग्निहोत्रं जुहोति जुहोत्यग्निहोत्रमिदेत्यग्निहोत्रं जुहोति अग्निहोत्रं जुहोति जुहोत्यग्निहोत्रमग्निहोत्रं जुहोति यत्र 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 जुहोत्यग्निहोत्रमग्निहोत्रं जुहोति यत्र यत्र अग्निहोत्रमित्यग्निहोत्रं जुहोति यत्र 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 जुहोति जुहोति यत्र यत्रैवैव यत्र यत्र जुहोति जुहोति यत्र यत्रैव यत्र यत्रैवैव यत्र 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 यत्रैवास्या आस्यैव यत्र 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 यत्रैवास्यान् यत्र यत्रेति यत्र यत्र एवास्या आस्यैवैवास्यन्यग्नन्यग्नमस्यैवैवास्यन्यग्नम् अस्यन्यग्नन्यग्नमस्यास्यन्यग्नं तदस्ततोऽन्यग्नमस्यास्यन्यग्नं तदः न्यग्नं तदस्ततोऽन्यग्नन्यग्नं तद एवैव ततोऽन्यग्नन्यग्नं तद एव न्यग्नमिति अग्नं तद एवैव तदस्तद एवैनमेनमेव तदस्तद एवैनम्